धर्मप्रियं धर्मभुवं धर्मस्थधर्मपोषकम् धर्मारिध्वान्ततरणिं श्रीकृष्णं प्रणमाम्यहम्। विज्ञाने विलयं गते प्रसरति क्षण्यन्तमश्यन्तरे दिग्मूढेषु भवाद्भगेषु परितः पीडेकशेषे विधौ कारुण्यादवतीर्य मुक्तिजननीं शिक्षामदाद्यामिमाम् साक्षादक्षर दिव्यधामनिलयस्तामन्वहं चिन्तये। संसारकर्दमविवर्तन पङ्किलानां नैर्मल्यमाकलयितुं व्रतितावताराम् आविद्य सन्तमस निर्हरणे समर्था मादेशपत्रि भवतीमनुचिन्तयामि। समस्तशास्त्रदुग्धाभिमध्योद्धृतमनुत्तमम् शिक्षापत्रमुतं किञ्चित् अमृतत्वाय कल्पते। शिक्षापत्रमुतं हिताय जगतामाविष्कृतं यन्मया मद्भक्तैरिदमादरादनुदिनं सेव्यं समस्तैरपि इत्यादिष्टमनुस्मरन् भगवतः प्रेम्णान्वहं यः पठेत् शिक्षापत्रमिदं स याति परमं धामाक्षरं शाश्वतम्। वामे यस्य स्थिता राधा सृष्ट यस्यास्ति वक्षसि वृन्दावनविहारन्तं श्रीकृष्णं हृदि चिन्तये। लिखामि सजानन्दस्वामी सर्वान् निजाश्रितान् नानादेशस्थितान् शिक्षापत्रिं वृत्तालयस्थितः भ्रात्रो रामप्रतापेच्छा रामयोर्धर्मजन्मनोः यावयोध्या प्रसादाख्य रघुवीराभिधौ सुतौ मुकुन्दानन्दमुख्याश्च नैष्टिका ब्रह्मचारिणः गृहस्थाश्च मया रामभट्टाध्याये मदाश्रयाः सधवा विधवा योषायाश्च मच्छिष्यताङ्गताः मुक्तानन्दादयो ये स्युः साधवश्चाखिलायपि स्वधर्मरक्षिकामेतैः सर्वे वाच्या सदाशिषः श्रीमन्नारायणस्मृत्या सहिताः शास्त्रसम्मताः एकाग्रेणैव मनसा पत्रीलेखः सहेतुकः अवधार्योऽयमखिलैः सर्वजीवहितावहः ये पालयन्ति मनुजाः सच्छास्त्रप्रतिपादितान् सदाचारान् सदा तेऽत्र परत्र च महासुखाः तानुलङ्घ्यात्र वर्तन्ते ये तु स्वैरं कुबुद्धयः त इहामुत्र च महत् लभन्ते कष्टमेव हि अतो भवद्भिर्मच्छिष्यैः सावधानतयाखिलैः प्रीत्यै तामनुसृत्यैव वर्तितव्यं निरन्तरम् कस्यापि प्राणिनो हिंसा नैव कार्यात्र मामकैः सूक्ष्मयूकामत्पुणादेरपि बुद्ध्या कदाचन देवतापितृयागार्थमप्यजादेश्च हिंसनम् न कर्तव्यमहिंसैव धर्मः प्रोक्तोऽस्ति यन्महान् स्त्रिया धनस्य वा प्राप्त्यै साम्राज्यस्य च वा क्वचित् मनुष्यस्य तु कस्यापि हिंसा कार्या न सर्वथा आत्मघातस्तु तीर्थेऽपि न कर्तव्यश्च न क्रुधा अयोग्याचरणात् क्वापि न विशोद्बन्धनादिना न भक्ष्यं सर्वथा मांसं यज्ञशिष्टमपि क्वचित् न पेयं च सुरामद्यमपि देवनिवेदितम् अकार्याचरणे क्वापि जाते स्वस्य परस्य वा अङ्गच्छेदो न कर्तव्यः शस्त्राद्यैश्च क्रुधापि वा स्तेन कर्म न कर्तव्यं धर्मार्थमपि केनचित् सस्वामिकाष्ठपुष्पादिनग्राह्यं तदनग्नया व्यभिचारो न कर्तव्यः पुंभिस्त्रीभिश्चमाश्रितैः द्युतादिव्यसनं त्याज्यं नाद्यं भङ्गादिमादकम् अग्राह्यानेन पक्वं यदन्नं तदुदकं च न जगन्नाथपुरोऽन्यत्र ग्राह्यं कृष्णप्रसाद्यपि मिथ्यापवादः कस्मिंश्चिदपि स्वार्थस्य सिद्धये नारोप्यो नापशब्दाश्च भाषणीया कदाचन
देवतातीर्थविप्राणां साध्वीनां च सतामपि वेदानां च न कर्तव्या निन्दा श्रव्या न च क्वचित् देवतायै भवेद्यस्यै सुरामां सनिवेदनम् यत्पुरो जादिहिंसा च न भक्ष्यं तन्निवेदितम् दृष्ट्वा शिवालयादीनि देवागाराणि वर्त्मनि प्रणम्यतानि तद्दैव दर्शनं कार्यमादरात् स्ववर्णाश्रमधर्मो यः सहातव्यो न केनचित् परधर्मो न चाचर्यो न च पाखण्डकल्पितः कृष्णभक्ते स्वधर्माद्वा पतनं यस्य वाक्यतः स्यात्तन्मुखान्न वैश्रव्या कथा वार्ताश्च वा प्रभोः स्वपरद्रोहजननं सत्यं भाष्यं न कर्भिजित कृतघ्नसङ्घस्तक्तव्यो लुञ्चाग्राह्या न कस्यचित् चोरपापे व्यसनिनां सङ्गः पाखण्डिनां तथा कामिनां च न कर्तव्यो जनवञ्चनकर्मणाम् भक्तिं वा ज्ञानमालम्य स्त्रीद्रव्यरसलोलुभाः पापे प्रवर्तमानाः स्युः कार्यस्तेषां न सङ्गमः कृष्णकृष्णावताराणां खण्डनं यत्र युक्तिभिः कृतं स्यात् तानि शास्त्राणि न मान्यानि कदाचन अगालितं न पातव्यं पानीयं च पयस्तथा स्नानादिनैव कर्तव्यं सूक्ष्मजन्तुमयम्भसा यदौषधं च सुरया सम्पृक्तं पललेन वा अज्ञातवृत्तवैद्येन दत्तं चाद्यं न तत्परित स्थानेषु लोकशास्त्राभ्यां निषिद्धेषु कदाचन मलमूत्रोत्सर्जनं च न कार्यं स्त्रीवनं तथा अद्वारेण न निर्गम्यं प्रवेष्टव्यं न तेन स्थाने सस्वामिकेवासक्कार्यो पृष्ट्वा न तत्पतिम् ज्ञानवार्ता श्रुतिर्नार्या मुखात् कार्या न पूरुषैः न विवादस्त्रिया कार्या न राज्ञा न च तज्जनैः अपमानो न कर्तव्यो गुरूणां च वरीयसाम् लोके प्रतिष्ठितानां च विदुषां शस्त्रधारिणाम् कार्यं न सहसा किञ्चित् कार्यो धर्मस्तु सत्वरम् पाठनीयाधीतविद्या कार्यः सङ्गोऽन्वहं सताम् गुरुदेवनुपेक्षार्थं न गम्यं रिक्तपाणिभिः विश्वासघातो न कार्यः स्वश्लाघास्वमुखेन च यस्मिन् परिहितेऽपि स्युर्दश्यान्यङ्गानि चात्मनः तदुष्यं वसनं नैव परिधार्यं मदाश्रितैः धर्मेण रहिता कृष्णभक्तिः कार्या न सर्वथा अग्ननिन्दाभयानैव त्याज्यं श्रीकृष्णसेवनम् उत्सवाहेषु नित्यं च कृष्णमन्दिरमागतैः पुंभिस्पृश्यानवनितास्तत्र ताभिश्च पूरुषाः कृष्णदीक्षां गुरौ प्राप्तैस्तुलसीमालिके गले धार्ये नित्यं चोर्ध्वपुण्ड्रं ललाटादौ द्विजातिभिः तत्तु गोपीचन्दनेन चन्दनेनाथवा हरेः कार्यं पूजावशिष्टेन केशरादियुतेन च तन्मध्येव कर्तव्यः पुण्ड्रद्रव्येण चन्द्रकः कुङ्कुमेनाथवा वृत्तो राधा लक्ष्मीप्रसादिना सच्छुद्राः कृष्णभक्तायै तैस्तु मालोर्ध्वपुण्ड्रके द्विजातिवद्धारणीये निजधर्मेषु संस्थितैः भक्तैस्तदितरेर्माले चन्दनादिन्धनोद्भवे धार्ये कण्ठे ललाटेऽथं कार्यं केवलचन्द्रकः त्रिपुण्ड्ररुद्राक्षधृतिर्येषां स्यात् स्वकुलागता तैस्तु विप्रादिभिः क्वापि न त्याज्या मदाश्रितैः एकात्म्यमेव विज्ञेयं नारायणमहेशयोः उभयोर्ब्रह्मरूपेण वेदेषु प्रतिपादनात् शास्त्रोक्तयापद्धर्मो यः सत्त्वल्पापदिकर्हिजित् मदाश्रितैर्मुख्यतया गृहीतव्यो न मानवैः प्रत्यहं तु प्रबोद्धव्यं पूर्वमेवोदयाद्रवेः विधाय कृष्णस्मरणं कार्यः शौचविधिस्ततः
उपविश्यैव चैकत्र कर्तव्यम् दन्तधावनम् स्नात्वा शुच्यम्बुना धौते परिधार्येत वाससि उपविश्य ततः शुद्धासने शुचिभूतले असङ्कीर्ण उपस्पृश्यम् प्राङ्मुखम् वोत्तरामुखम् कर्तव्यमूर्ध्वपुण्ड्रम् च कुम्भिरेव स चन्द्रकम् कार्यस्तधवनारीभिर्भाले कुङ्कुमचन्द्रकः पुण्ड्रम् वा चन्द्रको भालेन कार्यो मृतनाथया मनसा पूजनम् कार्यम् ततः कृष्णस्य चाखिलैः प्रणम्य राधा कृष्णस्य लेख्यार्थाम् ततयादरात् शक्त्या झपित्वा तन्मन्त्रम् कर्तव्यम् व्यावहारिकम् ये त्वम् वरीशवद्भक्ताः श्रुरिहात्मनिवेदिनः तैश्च मानसपूजान्तम् कार्यमुक्तक्रमेण वै शैली वा धातुजामूर्तिः शालग्रामूर्त्यैव तैः द्रव्यैर्यथाक्तैः कृष्णस्य जप्योऽथाष्टाक्षरो मनुः स्तोत्रादेरथ कृष्णस्य पाठः कार्यस्वशक्तितः तथा न धीतगिर्वाणैः कार्यम् तन्नाम कीर्तनम् हरेर्विधाय नैवेद्यम् भोज्यम् प्राशादिकम् ततः कृष्णसेवा परे प्रीत्या भवितव्यम् च दैः सदा प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः सम्बन्धा तत्क्रिया सर्वा भवन्त्येव हि निर्गुणाः भक्तैरेतैस्तु कृष्णायानर्पितम् वार्यपि क्वचित् नवेयम् नैव भक्ष्यम् च पत्रकन्दफलाद्यपि सर्वैरशक्तौ वार्धक्याद्गरीयस्यापदाथवा भक्ताय कृष्णमन्यस्मै दत्त्वा वृत्यम् यथा बलम् आचार्येणैव दत्तम् यदश्च तेन प्रतिष्ठितम् कृष्णस्वरूपम् तत्सेवम् वन्दमेवेतरत्तु यत् भगवन्मन्दिरम् सर्वैः सायम् गन्तव्यमन्वहम् नाम सङ्कीर्तनम् कार्यम् तत्रौच्चैराधिकापतेः कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात् वादित्रसहितम् कार्यम् कृष्णकीर्तनमुत्सवे प्रत्यहम् कार्यमित्थम् हि सर्वैरपि मदाश्रितैः संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति यादृशैर्यो गुणैर्युक्तस्तादृशेष तु कर्मणि योजनीया विचार्यैव नान्यथा तु कदाचन अन्नवस्त्रादिभिः सर्वैः स्वकीयाः परिचारकाः सम्भावनीयाः सततम् यथा योग्यम् यथा धनम् यद्रगुणो यः पुरुषस्तादृशा वचनेन सह देशकालानुसारेण भाषणीयो न चान्यथा गुरुभूपालवर्षिष्ठस्त्यागि विद्वत्तपस्विनाम् अभ्युत्थानादिना कार्यः सन्मानो विनयन्वितैः नौरो कृत्वा पादमेकम् गुरुदेव नृपन्तिके उपवेश्यम् सभायाम् च जानू बद्ध्वा न वाससा विवादो नैव कर्तव्यः स्वाचार्येण सह क्वचित् पूज्योन्न धनवस्त्रादेर्यथा शक्ति स चाखिलैः समायान्तम् निसंन्यासु प्रत्युद्गन्तव्यमादरात् तस्मिन् यात्तनुगम्यम् च ग्रामान्तावधिमच्छ्रितैः अपि भूरिफलम् कर्म धर्मापेतम् भवेद्यदि आचर्यम् तर्हि तन्नैव धर्मः सर्वार्थदोस्तिः पूर्वैर्महद्भिरपि यत् अधर्माचरणम् क्वचित् कृतम् स्यात् तत्तु न ग्राह्यम् ग्राह्यो धर्मस्तु तत्कृतः गुह्यवार्तादु कस्यापि प्रकाश्यानैव कुत्रचित् समदृष्ट्या न कार्यश्च यथाहार्चाव्यतिक्रमः विशेषनियमो धार्यश्चातुर्मास्येऽखिलैरपि एकस्मिन् श्रावणे मासि सत्त्वशक्तेस्तु मानवैः विष्णो कथाया श्रवणम् वाचनम् गुणकीर्तनम् महापूजा मन्त्रजपस्तोत्रपाठः प्रदक्षिणाः साष्टाङ्गप्रणतिश्चेति नियमायुत्तमामताः एतेष्वेकतमो भक्त्या धारणीयो विशेषतः एकादशीनाम् सर्वासाम् कर्तव्यम् व्रतमादरात् कृष्णजन्मदिनानाम् च शिवरात्रेः सत्सवम्
उपवासदिने त्याज्या दिवा निद्रा प्रयत्नतः उपवासस्तया नैषेन्मैथुनेनैव यनृणाम् सर्ववैष्णवराजश्रीवल्लभाचार्यनन्दनः श्रीविठ्ठलेश कृतवान्यमृतोत्सवनिर्णयम् कार्यास्तमनुसृत्यैव सर्व एव व्रतोत्सवाः सेवारीतिश्च कृष्णस्य ग्राह्या तदुदितैव हि कर्तव्याद्वारिका मुख्यतीर्थयात्रा यथाविधि सर्वैरपि यथाशक्तिभाव्यम् दीनेषु वत्सलैः विष्णुः श्रियो गणपतिः पार्वती च दिवाकरः एता पूज्यतया मान्या देवता पञ्चमामकैः भूतादिवद्रवे क्वापि वर्म नारायणात्मकम् जप्यम् च हनुमन्मन्त्रो जप्यो न क्षुद्रदैवतः रवेरिन्दोश्चोपरागे जायमाने पराक्रियाः हित्वा सुसुतिभिः सर्वैः कार्यकृष्णमनुर्जपः जातायामथ तन्मुक्तौ कृत्वा स्नानम् सतैलकम् देयम् दानम् गृहि जनैः शक्यान्यैश्वर्त्यैश्वरः जन्मा शौचम् मृता शौचम् स्वसम्बन्धानुसारतः पालनीयम् यथा शास्त्रम् चातुर्वर्ण्यधनिर्मम भाव्यम् समदमक्षान्ति सन्तोषादिगुणान्वितैः ब्राह्मणैः शौर्यधैर्यादिगुणोपेतैश्च बाहुजैः वैश्यैश्चक्षुषि वाणिज्यकुशीदमुखवृत्तिभिः भवितव्यम् तथा शूद्रैर्द्विजसेवादिवृत्तिभिः संस्काराश्चाह्लिकम् साद्धम् यथा कालम् यथा धनम् स्वस्वगृह्यानुसारेण कर्तव्यम् च द्विजन्मभिः अज्ञानाज्ञानतो वापि गुरुवालघुपातकम् क्वापि स्यात्तर्हिम् तत्प्रायश्चित्तम् कार्यम् स्वशक्तितः वेदाश्च व्याससूत्राणि श्रीमद्भागवताभिधम् पुराणम् भारते तु श्रीविष्णोर्नाम सहस्रकम् तथा श्रीभगवद्गीता नीतिस्तविदुरोदिता श्रीवासुदेव माहात्म्यम् स्कान्दवैष्णवखण्डकम् धर्मशास्त्रान्तर्गता च याज्ञवल्क्यर्षस्मृतिः एतान्यष्टममेष्टानि सच्छास्त्राणि भवन्ति हि स्वहितेच्छुभिरेतानि मच्छिश्चैः सकलैरपि श्रोतव्यान्यथ पाठ्यानि कथनीयानि च द्विजैः तत्राचारव्यवहृति निष्कृतानाम् च निर्णये ग्राह्यामिताक्षरोपेता याज्ञवल्क्यस्य च स्मृतिः श्रीमद्भागवतस्यैषु स्कन्धो दशमपञ्चमौ सर्वाधिकतया ज्ञेयो कृष्णमाहात्म्यबुद्धये दशमपञ्चमस्कन्धो याज्ञवल्क्यस्य च स्मृतिः भक्तिशास्त्रम् योगशास्त्रम् धर्मशास्त्रम् क्रमेण मे शारीरकाणाम् भगवद्गीतायाश्चावगम्यताम् रामानुजाचार्यकृतम् भाष्यमाध्यात्मिकम् मम एतेषु यानि वाक्यानि श्रीकृष्णस्य वृषस्य च अत्युत्कर्षपराणि स्युस्तथा भक्तिविरागयोः मन्तव्यानि प्रधानानि तन्येवेतरवाक्यतः धर्मेण सहिता कृष्णभक्तिः कार्येति तद्रहः धर्मो ज्ञेयः सदाचारः श्रुतिस्मृत्युपपादितः महात्म्यज्ञानयुग्भूरि स्नेहो भक्तिश्च माधवे वैराग्यम् ज्ञेयमप्रीति श्रीकृष्णेतरवस्तुषु ज्ञानम् च जीवमायेशरूपाणाम् सुष्ठुवेदनम् हृत्स्थाणुसूक्ष्मश्चिद्रूपो ज्ञाता व्याप्याखिलम् तनुम् ज्ञानशक्त्या स्थितो जीवो ज्ञेयोच्छेद्यादिलक्षणः त्रिगुणात्मातमः कृष्णशक्तिर्देहतदीययोः जीवस्य चाहम् ममता हेतुर्मायावगम्यताम् हृदये जीववज्जीवेऽन्तर्यामितया स्थितः ज्ञेयः स्वतन्त्र ईशौसौ सर्वकर्मफलप्रदः स श्रीकृष्णः परम् ब्रह्म भगवान् पुरुषोत्तमः उपास्य इष्टदेवो नः सर्वाविर्भावकारणम् स राधया यतो ज्ञेयो राधा कृष्ण इति प्रभुः रुक्मिण्या रमयोपेतो लक्ष्मीनारायणः स हि
ज्ञेयोऽर्जुनेन युक्तोऽसौ नरनारायणाभिधः बलभद्रादियोगेन तत्तन्नामोच्यते स च एते राधादयो भक्तास्तस्य स्युपार्श्वतः क्वचित्तदङ्गेति स्नेहात् स तु ज्ञेयस्तदैकलः अतश्चास्य स्वरूपेषु भेदो ज्ञेयो न सर्वथा चतुरादिभुजत्वं तु द्विबाहोस्तस्य चैच्छिकम् तस्यैव सर्वथा भक्तिः कर्तव्यामनुजैर्भुवि निःश्रेयसकरं किञ्चित् ततोऽन्यन्नेति दृश्यताम् गुणिनाम् गुणवत्ताय ज्ञेयम् ह्येतत्परम् फलम् कृष्णे भक्तिश्च सत्सङ्गोऽन्यथा यान्ति विदोऽप्यधः कृष्णस्तदवताराश्च ध्येयास्तत्प्रतिमापि च न तु जीवानुदेवाद्य भक्ता ब्रह्मविदोऽपि च निजात्मानम् ब्रह्मरूपम् देहत्रयविलक्षणम् विभाव्यते न कर्तव्या भक्तिः कृष्णस्य सर्वदा श्रव्य श्रीमद्भागवत दशमस्कन्धयादरात् प्रत्यहं वा सकृद्वर्षैर्वर्षैवाच्योऽथ पण्डितैः कारणीया पुरश्चर्या पुण्यस्थानेश्च शक्तितः विष्णुनाम सहस्रादेश्चापि कार्यर्थितप्रदा देव्यामापदि कष्टायां मानुष्यां वा गदादिषु यथा स्वपररक्षा स्यात् तथा वृत्त्यं न तन्यथा देशकालवयोवित्तजातिशक्त्यनुसारतः आचारो व्यवहारश्च निःस्पृतं चावधार्यताम् मतं विशिष्टाद्वैतं मे गोलोको धाम चर्चितम् तत्र ब्रह्मात्मना कृष्णसेवा मुक्तिश्च गम्यताम् एते साधारणा धर्मा पुंसां सैनां च सर्वतः मदाश्रितानां कथिता विशेषानथ कीर्तये मध्येष्ठावरदभ्रातुर्सुताभ्यां तु कदाचन स्वासन्न सम्बन्धहीना नोपदेश्या हि योषितः न स्पृष्टव्यास्तथा क्वापि भाषणीयास्तथा नहि क्रौर्यं कार्यं न कस्मिंश्चिन्न्यासो रक्ष्यो न कस्यचित् प्रतिभूत्वं न कस्यापि कार्यं च व्यावहारिके भिक्षया पदतिक्रम्या न तु कार्यं ऋणं क्वचित् स्वशिष्यार्पितधन्यश्च कर्तव्यो विक्रयो न च जीर्णं दत्त्वा नवीनं तु ग्राह्यं तन्नेष विक्रयः भाद्रशुक्लचतुर्थ्यां च कार्यं विघ्नेशपूजनम् ईशकृष्णचतुर्दश्यां कार्यार्चा च हनूमतः मदाश्रितानां सर्वेषां धर्मरक्षणहेतवे गुरुत्वे स्थापिताभ्यां च ताभ्यां दीक्षा मुमुक्षवः यथाधिकारं संस्थाप्य स्वे स्वे धर्मे निजाश्रिताः मान्याः सन्तश्च कर्तव्यः सच्छास्त्राभ्यासयादरात् मया प्रतिष्ठापितानां मन्दिरेषु महत्सु च लक्ष्मीनारायणादीनां सेवा कार्या यथाविधि भगवन्मन्दिरं प्राप्तो यन्नार्थी कोऽपि मानवः आदरात् तु सम्भाव्यो दानेनान्नश्च शक्तितः संस्थाप्य विप्रं विद्वांसं पाठशालां विधाप्य च प्रवर्तनीया सद्विद्या भुवि यत्सुकृतं महत अथैतयोस्तु भार्याभ्यामाज्ञयापत्युरात्मनः कृष्णमन्त्रोपदेशश्च कर्तव्यः स्त्रीभ्येव हि शासनसम्बन्धहीना नरास्ताभ्यां तु कर्विदित न स्पृष्टव्या न भाष्याश्च तेभ्यो दर्शन्मुखं न च